ओम नमो भगवते वासुदेवाय। अथ दीपमाहात्म्यकथनं नाम चतुर्विंशोऽध्यायः। मणिग्रीव उवाच, चमत्कारपुरे रम्ये विद्वज्जनसमाकुले मम वासमभवत् तत्र धर्मपत्न्या सह द्विज। धनाढ्यस्य पवित्रस्य परोपकृतिशालिनः कदाचिद्दैवयोगेन दुर्बुद्धिः समपद्यत। निजधर्मपरित्यागः कृतो मे दुष्टबुद्धिनां परस्त्रीसेवनं नित्यम् अपेयं पीयते स्मः। चौर्यहिंसा परश्चाहं परित्यक्तः स्वबन्धुभिः बृहद्बलेन भूपेन मद्गृहं लुण्ठितं तदा। अवशिष्टं च यत्किञ्चित् गृहीतं बन्धुभिर्धनम् एवं तिरस्कृतः सर्वैर्वनवासमचीकरम्। कृत्वा जीववधं नित्यं जीवेयं भार्यया सह एतस्मिन् विपिने घोरे वसतो मे दुरात्मनः। कुरुष्वानुग्रहं ब्रह्मन् पापयुक्तस्य साम्प्रतं प्राचीनपुण्यपुञ्जेन सम्प्राप्तो गहने भवान्। तवाहं शरणं यातः सपत्नीको महामुने उपदेशप्रसादेन कृतार्थी कर्तुमर्हसि। येन मे तीव्रदारिद्र्यं विलयं याति तत्क्षणात् अतुलं वैभवं लब्ध्वा विचरामि यथा सुखम्। उग्रदेव उवाच, कृतार्थोऽसि महाभाग, यदातिथ्यं कृतं मम अतस्ते भावि कल्याणं सपत्नीकस्य साम्प्रतं। विना व्रतैर्विना तीर्थैर्विना दानैरयत्नतः दारिद्र्यं ते लयं याति यथा निर्धारितं मया। अतः परं तृतीयोऽस्ति मासः श्रीपुरुषोत्तमः भवद्भ्यां तत्र विधिना दम्पतीभ्यां प्रयत्नतः। कर्तव्यं दीपदानञ्च पुरुषोत्तमतुष्टये तेन ते तीव्रदारिद्र्यं समूलं नाशमेष्यति। तिलतैलेन कर्तव्यः सर्पिषा वैभवे सति तयोर्मध्ये न किञ्चित् ते काननी वसतोऽधुना। इङ्गुदीजेन तैलेन दीपः कार्यस्त्वया नघ यावन्मासं सनियमं मणिग्रीवस्त्रिया सह। अस्मिन् सरोवरे स्नात्वा सह पत्न्या निरन्तरम् एतमेव हि कर्तव्यं मासमात्रं त्वया वने। अयमेवोपदेशस्तु सपत्नीकाय मे कृतः त्वदातिथ्यप्रसन्नेन मया निगमनिश्चितः। अवैधं दीपदानं हि रमावृद्धिकरं नृणां विधिना क्रियमाणं चेत् किं पुनः पुरुषोत्तमे। वेदोक्तानि च कर्माणि दानानि विधिनानि विविधानि च पुरुषोत्तमदीपस्य दीकलां नार्हन्ति षोडशी। तीर्थानि सकलान्येव शास्त्राणि सकलानि च पुरुषोत्तमदीपस्य कलां नार्हन्ति षोडशीम्। योगो ज्ञानं तथा साङ्ख्यं तन्त्राणि सकलान्यपि पुरुषोत्तमदीपस्य कलां नार्हन्ति षोडशीम्। कृच्छ्रचान्द्रायणादीनि व्रतानि निखिलानि च
पुरुषोत्तम दीपस्य कलाम नार्हन्ति षोडशी। वेदाभ्यासो गया श्राद्धं गोमती तट सेवनं पुरुषोत्तम दीपस्य कलाम नार्हन्ति षोडशी। उपराग सहस्राणि व्यतिपात शतानि च पुरुषोत्तम दीपस्य कलाम नार्हन्ति षोडशी। कुर्वादि क्षेत्रवर्याणि दंडकादि वनानि च पुरुषोत्तम दीपस्य कलाम नार्हन्ति षोडशी। एतद् गुह्यतमं वत्सं नाख्येयं यस्य कस्यचित् धनधान्य पशुव्रात पुत्र पौत्र यशस्करं वंध्या वंध्यत्वशमनं अवैधव्यकरं स्त्रियाः राज्यदं राज्यभ्रष्टस्य चिन्तितार्थकरं नृणां। कन्या विन्देत भर्तारं गुणिनं चिरजीविनं कांतार्थी लभते कांतां सुशीलां च पतिव्रतां। विद्यार्थी लभते विद्यां सुसिद्धिं सिद्धिकामुकः कोशकामो लभेत् कोशं मोक्षार्थी मोक्षमाप्नुयात्। विना विधिं विना शास्त्रं यः कुर्यात् पुरुषोत्तमे दीपं तु यत्र कुत्रापि कामितं सर्वमाप्नुयात्। किं पुनर्विधिना वत्स दीपदानं प्रयत्नतः तस्माद् दीपः प्रकर्तव्यो मासे श्री पुरुषोत्तमे। एतदुक्तं मया तेद्य तीव्रदारिद्र्यनाशनं स्वस्तिते स्तु गमिष्यामि संतुष्टः सेवया तव। इत्युक्त्वा विप्रवर्योऽसौ प्रयागं संजगामः द्विभुजं मुरलीहस्तं मनसा श्रीहरिं स्मरन् अनुगत्वोग्रदेवं तं कियन्मासं निजाश्रमात् पुनरावव्रतुर्नत्वा दंपती हृष्टमानसौ आसाद्य स्वाश्रमं भक्त्या पुरुषोत्तममानसौ निन्यतुर्मासयुगलं द्विजभक्तिपरायणौ। गते मासद्वये श्रीमान् आगतः पुरुषोत्तमः तौ तस्मिंश्चक्रतुर्दीपं गुरुभक्तिपरायणौ। इङ्गुदीजेन तैलेन वैभवार्थमतन्द्रितौ एवं तयोः कृतवतोर्जगाम पुरुषोत्तमः। उग्रदेवप्रसादेन विनिर्धूतमनोमलौ कालस्य वशमापन्नौ पुरन्दरपुरीङ्गतौ। तत्रत्यं भोगमासाद्य पृथिव्यां भारताजिरे उग्रदेव प्रसादेन वरं जनुरवापतुः। वीरबाहुसुतस्त्वं च चित्रबाहुरिति श्रुतः पूर्वस्मिन् यो मणिग्रीवो मृगहिंसापरायणः। इयं चन्द्रकला नाम्नि महिषी याधुना तव सुन्दरीति समाख्यात पुनर्जनुषितेऽङ्गनम्। पातिव्रत्येन धर्मेण तवाद्याङ्गार्धहारिणी पतिव्रता हिया नारी पतिपुण्यार्धभागिनी। कृतेन दीपदानेन मासे श्रीपुरुषोत्तमे इङ्गुदीजेन तैलेन तव राज्यमकण्टकम्। किं पुनः सर्पिषा दीपं तिलतैलेन वा पुनः यः करोति ह्यखण्डं वै मासे श्रीपुरुषोत्तमे। पुरुषोत्तमदीपस्य फलमेतन्न संशयः किं पुनश्चोपवासाद्यैश्चरतः पुरुषोत्तमम्। वाल्मीकिरुवाच चित्रबाहुचरितं पुरातनं सन्निरूप्य कलशोद्भवो मुनिः सत्कृतिं समधिगम्य तत्कृताम् अक्षयाशिषमुदीर्य निर्ययौ।
इति श्री बृहन्नारदीय पुराणे पुरुषोत्तम मास महात्म्ये श्री नारायण नारद संवादे दृढधनवोपाख्याने दीपमाहात्म्य कथनं नाम चतुर्विंशोऽध्यायः श्री पुरुषोत्तमार्पणमस्तु।